वैकुंठ दर्शन फाउंडेशन में आप सबका स्वागत है। हाय, मैं हूँ शांतनु। हमारा आज का विषय है अंतर्पवित्रीकरण एक मंत्र। यह भगवान विष्णु के एक अत्यंत दिव्य और शक्तिशाली मंत्र है। नियमित रूप से इसका जाप करने से अंतर्मन अत्यंत पवित्र होता है। तो चलिए शुरू करते हैं। पहले किसी भी आसन में बैठ जाए जिसमें भी आप कंफर्टेबल हो। अपने हाथों को अपने घुटनों पर रखें। आपके हाथ किसी भी मुद्रा में रह सकता है। अब 3 बार गहरा सांस लीजिए। सांस भरिए, रोके रखिए और फिर धीरे धीरे छोड़ दीजिए। अब चौथा बार सांस भरिए, रोके रखिए, फिर धीरे धीरे छोड़ते हुए अपना आंखें बंद करें। अपने मन को पूरी तरह शांत कर दें। इस पवित्र ध्वनि पर ध्यान केंद्रित करें। तत्पश्चात मन ही मन इस मंत्र को जप करें। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ओम अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः शरेत् पुण्डरीकाक्ष सा वाज्यभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। ॐ अपवित्रो पवित्र वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्ष स वाज्याभ्यन्तरः शुचिः। पवित्र एवं अपवित्र किसी भी अवस्था में जो भगवान पुंडरीकाक्ष को स्मरण करे वो अंतर और बाह्य रूप से पवित्र हो जाता है। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। भगवान विष्णु जो इस संसार के परमेश्वर है, जो परम तत्व परमात्मा है, उनसे पवित्र कोई भी नहीं। समस्त पापों को धोने वाले गंगा जो उन्हीं के चरण के नख से निकलता है, ब्रह्मा के कमंडल में स्थित होकर पुनः शंकर के जटा में स्थित होते हैं। गंगा के उस पवित्र नदी और पवित्र धारा के स्रोत साक्षात परमात्मा परम पुरुष विष्णु है। इस मंत्र के नियमित रूप से जाप से अंतर्मन गंगा के भांति पवित्र हो जाता है। उसके स्पर्श मात्र से किसी की हृदय को अत्यंत पवित्रता की अनुभूति होती है। अपवित्रता उससे दूर भागती है, कोई भी अशुद्धता उसे छू भी नहीं सकता। इसलिए नियमित रूप से इस मंत्र का जप करना चाहिए। अब पुनः श्वास भरिए, रोके रखिए और छोड़े। फिर से दोहराए, फिर से दोहराए। अब धीरे धीरे अपना आंखें खोलें। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। यह पूर्ण है, वह भी पूर्ण है। पूर्ण में से अगर पूर्ण को निकाला जाए तो जो शेष रहे वह भी पूर्ण है। मैं पूर्ण हूँ, तुम पूर्ण हो, ये समस्त संसार पूर्ण है। पूर्णता में ही पूर्णता का सार छुपा हुआ होता है। ओम शांति शांति शांति। सुशांतिर्भवतु। Thank you.